नमो नमः। प्रिय छात्राः, अहं भावयामि यत् भवन्तः सर्वे अपि कुशलिनः सन्ति। इदानीम् अहम् एकं सुभाषितं गायामि, सावधानतया शृण्वन्तु। यो हि स्वधर्मनिरतः स तेजस्वी भवेदिह, विना स्वधर्मान्न सुखम्, स्वधर्मो हि परं तपः। अस्य सुभाषितस्य भावः अस्ति यत् यः मनुष्यः स्वधर्मे अर्थात् निज कर्तव्ये संलग्नः भवति स एव जनः अस्मिन् संसारे तेजस्वी भवति। स्वकर्तव्यपालनं विना सुखं नास्ति, यतः स्वकर्तव्यस्य निष्ठया पालनम् एव परमं तपः कथ्यते। प्रिय छात्राः, अद्य वयम् अष्टमकक्षायाः संस्कृतपाठ्यपुस्तकस्य दीपकम् इत्यस्य 10मं पाठं पठिष्यामः, यस्य शीर्षकम् अस्ति सन्निमित्ते वरं त्यागः। प्रिय छात्राः, संस्कृत वाङ्मये कथा साहित्यस्य विशिष्टं स्थानम् अस्ति। कथानां द्वारा जीवन सम्बद्धाः विविधाः अपि उपदेशाः प्रेरणाः च रोचकतया सहजतया च प्रस्तूयन्ते। संस्कृतस्य सम्पूर्णमपि कथासाहित्यम् अत्यन्तं समृद्धं वैविध्यपूर्णं च अस्ति। अत्र अनेके अपि कथाग्रन्थाः उपलभ्यन्ते, यत्र अनेकाः रोचकाः भावपूर्णाः च कथाः सन्ति, यथा पंचतन्त्रम्, हितोपदेशः, शुकसप्ततिः इत्यादयः। अयं पाठः हितोपदेशः इत्यस्मात् कथाग्रन्थात् स्वीकृतः। अत्र एकः राजा अस्ति, शूद्रकः। तस्य सेवायाम् एकः वीरवर नामकः कर्तव्यनिष्ठः राजपुत्रः नियुक्तः भवति। अत्र तस्य राजपुत्रस्य कर्तव्यनिष्ठायाः राष्ट्रभक्तेः च वर्णनं विद्यते। वीरवरः राज्ञः राष्ट्रस्य च रक्षणाय स्वप्राणानपि अर्पयितुम् उद्यतः भवति। तस्य स्वामिभक्तिः, राष्ट्राय समर्पणभावः च प्रेरणाप्रदः विद्यते। अस्तु, इदानीं वयम् इमं पाठं विस्तरेण पठामः। एकदा शोभावती नाम्नी काचन नगरी आसीत्। तत्र शूद्रको नाम एकः महापराक्रमी, नानाशास्त्राणां ज्ञाता, पूतचरित्रः च महीपतिः निवसति स्म। अथ एकदा वीरवर नामकः एकः राजपुत्रः वृत्त्यर्थम् अर्थात् आजीविकां प्राप्तुं कस्मादपि देशात् राजद्वारम् आगच्छत्। तेन सह वेदरता नाम्नी तस्य पत्नी, शक्तिधरो नाम सुतः, वीरवती नाम्नी कन्या च आगताः। राजभवनं प्राप्य वीरवरः द्वारपालं वदति, भोः प्रतिहार, अहं वृत्त्यर्थम् आगतः एकः राजपुत्रः अस्मि। तस्मात् मां स्वस्वामिनः समीपं नय। तदा दौवारिकः तं राजपुत्रं वीरवरं प्रभोः शूद्रकस्य समीपं नयति। वीरवरः राजानं प्रणम्य विनयपूर्वकं वदति, देव, यदि सौभाग्येन अहं भवतः सेवायां नियोजितः भवामि, तर्हि भवतः यदादेशः भविष्यति तत् श्रद्धया पालयिष्यामि इति। राजा वीरवरं पृच्छति, वीरवर, तव वेतनं किं भविष्यति? वीरवरः उत्तरति,
महाराज, प्रतिदिनं केवलं 400 सुवर्णमुद्राः एव। राजा पृच्छति, अस्तु, सेवायै तव समीपे कानि संसाधनानि सन्ति? वीरवरः वदति, इमौ बाहू, एषः खड्गश्च। राजा वदति, अस्तु, एतत्तु सम्भवं नास्ति, भवान् गच्छतु। तच्छ्रुत्वा वीरवरः राजानं प्रणम्य राजसभायाः निर्गच्छति। तस्य गमनानन्तरं मन्त्री वदति, देव, वयं केवलं दिनचतुष्टयस्य वेतनं दत्त्वा अस्य परीक्षणं कर्तुं शक्नुमः यत् अस्य एतावद् वेतनम् उचितमस्ति न वा? तदा मन्त्रिणां वचनात् सः राजपुत्रः वीरवरः महाराजेन नियोजितः। अनन्तरं सः राजपुत्रः प्रतिदिनं प्रभातकाले एव स्ववेतनस्य अर्धं भागं देवेभ्यः यच्छति। ततः अवशिष्टम् अर्धं भागं दरिद्रेभ्यः ददाति। पुनश्च अवशिष्टं चतुर्थभागं स्वपत्न्याः हस्ते भोजनादीनां व्यवस्थायै समर्पयति। ततः च स्वखड्गं स्वीकृत्य अहर्निशं राजद्वारमेव रक्षति। यदा राजा स्वयमेव तम् आदिशति तदैव सः स्वगृहं गच्छति। एकदा कृष्णपक्षस्य चतुर्दश्यां सः राजा शूद्रकः कमपि करुणरोदनध्वनिं श्रुतवान्। तदा राजा वीरवरं तं ध्वनिम् अनुसर्तुम् आदिशति। वीरवरः तं ध्वनिम् अनुसरन् प्रचलति। तदा राजा स्वमनसि चिन्तयति, अहो, अस्मिन् गहने अन्धकारे सः राजपुत्रः कथम् एकाकी गन्तुं शक्नोति? भवतु, अहमपि तस्य पृष्ठतः गच्छामि, पश्यामि च यदयं ध्वनिः कुतः आयाति। तदा राजापि खड्गं स्वीकृत्य तं राजपुत्रम् अनुसरन् नगरात् बहिः गच्छति। इदानीं राजपुत्रः वीरवरः नगरात् बहिः गत्वा एकां दिव्याभरणैः भूषितां सुन्दरीं रोदनपरां पश्यति। तदा वीरवरः तां पृच्छति, अम्ब, त्वं का असि? किमर्थं विलापं चकरोषि? सा वदति, वत्स, अहम् एतस्य भूपालस्य शूद्रकस्य राजलक्ष्मीः अस्मि। चिरकालात् अस्य राज्ये सुखेन निवसामि। परञ्च अद्य प्रभृति तृतीये दिवसे राजा पञ्चत्वं यास्यति, अर्थात् मृत्युं प्राप्स्यति। तदाहम् अनाथा भविष्यामि। अतः इदानीम् अत्र न स्थास्यामि इति चिन्तयित्वा एव अहं क्रन्दामि। तदा वीरवरः तां प्रणिपत्य पृच्छति, भगवति, किम् अस्ति कश्चित् उपायः अत्र, येन भवत्याः पुनरपि अत्र चिरवासः भवेत्, मम स्वामी च चिरकालं जीवेत्? राजलक्ष्मीः वदति, पुत्र, अस्ति एकः उपायः, परञ्च दुस्साध्यः स उपायः। उच्यतां मातः, कः स उपायः इति वीरवरः पृच्छति। तदा राजलक्ष्मीः वदति, श्रूयतां पुत्र, यदि त्वं स्वस्य सर्वतः प्रियं वस्तु प्रसन्नमुखेन भगवत्यै सर्वमङ्गलायै समर्पयति, तदा अयं राजा शूद्रकः वर्षाणां शतमपि इतोपि जीविष्यति। अहं च सुखेन अस्य राज्ये निवासं करिष्यामि इति उक्त्वा सा भगवती राजलक्ष्मीः तस्य सम्मुखात् अदृश्यताम् अगच्छत्।
अस्तु छात्राः, अद्यतनी कथा अत्रैव विरम्यते। अधुना भवन्तः चिन्तयन्तु, कल्पनां वा कुर्वन्तु यत् राजपुत्रः वीरवरः किं करिष्यति। चिन्ता मास्तु, अग्रे किं भविष्यति इत्येतत् वयं ज्ञास्यामः अस्याः कथायाः अग्रिमे भागे। यतोहि इयं कथा पाठद्वये विस्तृता अस्ति। अस्मिन् पाठे तु एतावदेव। आशासे यत् भवन्तः भवत्यश्च अस्य पाठस्य आनन्दम् अनुभूतवन्तः, अस्याः कथायाः भावम् अवगतवन्तः। भवताम् उत्तमं स्वास्थ्यम्, अध्ययने च रुचिं कामयमानः साम्प्रतम् अहं विरमामि। वदतु संस्कृतं, जयतु भारतम्। धन्यवादः। नमो नमः।